मे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने रामनामवरानने ओन्नमहिते ओदक्कवरोदर्क समस्ता सभृतमो नमः नरको नरको वातं मजीवानजीवत्तते नरकान्तरवदाब्जवैचर्यापरान् नरान् विनायकाद्यचापराब्जचरितः पदे तत्तना तत्राणं कुर्यस्ते पर्यवासिकां पश्चादुष्यपदध्वंसा सात्वं न अनिति व्यक्तादिभवम् असरो हि सुरक्लेशातरो नरकानामकं तस्य हन्ता सतां चिन्ता सन्ताप यन्तर्गृह्णा किं विशेषणाग्नन्ते कार्यं जिघ्नस्तेषमधीश्वरम् अरब्दाशुभकार्याणां विरुद्ध्यश्च हीनायकम् अजामिलो द्विजः पूर्वमत्यज प्रमाथेनात्तान् सुसुराश्रैकस्य भाजकाम् तत्कुतो वा तत्र चक्रमाम् इति चिन्तया चेनापि सन्देहं चिन्तिमन्दरे गङ्गासेतो पापभङ्गकरौ अकोपुरता प्रभुः अयानस्य याक्तिष्ठो नाभिवत्वा वदाचकम् पुरहि तस्य भो गङ्गा शिवायस्य सतां सदा वादिराजा इति प्रोक्तं दोस्तमेतत् पठन् सदा वादे विजयो माप्नोति नादो यत्ति कदाचनम् अन्धकारातमोघोरं पुरुषं पृष्ठविङ्गणं पश्यामि भयसन्तस्तः पाशहस्तामीवान्तकं ततोऽहं पुण्डरीकाक्षामुच्चतं शरणं गतः धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः यात्वा नारायणं देवं सर्वप्रदवानाशनं वैष्णवं कवचं बद्ध्वा विचारामि महीतले अप्रदष्टोऽस्मि भूतानां सर्वदेवामयो ह्यहं स्मरेणाद्देवदेवस्य विष्णोरमितते रमिता तेजसः सिद्ध्यर्थवतु मे नित्यं यथा मन्त्रवद्याहृतं ते हि चिन्तन्तं पाप्माने मम हिंसातु हिंसकान् राक्षसेषु पिशाचेषु कान्तारेष्वष्टविषविषुचः विवादे राजमार्गेषु द्यूतेषु कलहेषु च नदी सन्तारणे घोरे सप्ता सम्प्राप्ते प्राणसंशये अग्निच्छौदा निपातेषु सर्वग्रहनिवारणे विद्युत्सत्त्वं विषोद्वेगा रोगो वा विघ्नसङ्कटे जपे मेष्टा जपन् नित्यं शरीरे भयमागते अयं भगवतो मन्त्रो मन्त्राणां परमो महन् विख्यातं कवचं गुह्यं सर्वपापप्रणाशनं सुमया कृता निर्माणकल्पान्तरहनं महतो अनाद्यन्ता जगद्दिशा पद्मनाभा नमो